श्रीमदखिलमहीमण्डलमण्डनधरणिधरमण्डलाखण्डलस्य निखिलसुरासुरवन्दितवराहक्षेत्रविभूषणस्य शेषाचलगरुडाचलवृषभाचलनारायणाचलाञ्जनाचलादिशिखरिमालाकुलस्य नादमुखबोधनिधि वीधिगुणसाभरणसत्त्वनिधि भक्तिगुणपूर्ण श्रीशैलपूर्णगुणवशं वद परमपुरुषकृपापूर विभ्रमदतुङ्गशृङ्गगणद्गगनगङ्गासमालिङ्गितस्य श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणानां गणपतिं त्वा गणानां त्वा गणपतिं त्वा गणपतिगुं हवामहे गणपतिं त्वा गणपतिगुं हवामहे गणपतिगुं हवामहे गणपतिगुं हवामहे कविगुं हवामहे गणपतिगुं हवामहे कविं वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् तत्सवितुस्तत्तत्सवितुर्वरेण्यं वरेण्यगुं सवितुस्तत्तत्सवितुर्वरेण्यं सवितुर्वरेण्यं वरेण्यगुं सवितुर्वरेण्यं भर्गो वरेण्यगुं सवितुर्वरेण्यं भर्गः वरेण्यं भर्गो वरेण्यं भर्गो देवस्य भर्गो वरेण्यं भर्गो देवस्य भर्गो देवस्य धीमहि देवस्य भर्गो देवस्य धीमहि देवस्य धीमहि धीमहीति धीमहि सक्तुमिव तित उना पुनन्तो यत्र धीरा मनसा वाचमक्रत यो ब्रह्मा ब्रह्मणवज्जहार प्राणेश्वरकृत्तिवासा पिनाकी ईशानो देवः स नः आयुर्दधातु तस्मै जुहोमि हविषाकृतेन विभ्राजमानः शरीरस्य मध्याद्रोचमानो घर्मरुचिर्य आगात् समृत्युपाशानपनत्य घोरानिहायुषेण कृतमत्तु देवः ब्रह्मज्योतिर्ब्रह्मभक्तेषु गर्भय्यमाददात् पुरुरोपं जयन्तम् सुवर्णरम्भग्रहमर्कमर्जन्तमायुषे वर्धयामो कृते ॐ यस्ते मन्यो विदध्वज्रसायकसह वोजः पुष्यति विश्वमानुषक साह्यामता समार्यन्त्वया युजा सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरेवास देवो मन्युर्होता वरुणो जातवेदाः मन्युं विष ईळते मानुषीर्जाः पाहि नो मन्यो तपसा सजोषाः नमः सोमाय नमो नमः सोमाय च सोमाय नमो नमः सोमाय च
सोमाय च सोमाय सोमाय च रुद्राय रुद्राय च सोमाय सोमाय च रुद्राय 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 च रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय रुद्राय च नमो नमश्च रुद्राय रुद्राय च नमः च नमो नमश्च च नमस्ताम्राय ताम्राय नमश्च च नमस्ताम्राय नमस्ताम्राय ताम्राय नमो नमस्ताम्राय च ताम्राय नमो नमस्ताम्राय च ताम्राय च ताम्राय ताम्राय चारुणाय रुणाय च ताम्राय ताम्राय चारुणाय चारुणाय रुणाय च चारुणाय च चारुणाय च चारुणाय च अरुणाय च चारुणाय रुणाय च नमो नमश्चारुणाय रुणाय च नमः च नमो नमश्च च नमः शङ्गाय शङ्गाय नमश्च च नमः शङ्गाय नमः शङ्गाय शङ्गाय नमो नमः शङ्गाय च शङ्गाय नमो नमः शङ्गाय च शङ्गाय च शङ्गाय शङ्गाय च पशुपतये पशुपतये च शङ्गाय शङ्गाय च पशुपतये च पशुपतये पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये पशुपतये च नमो नमश्च पशुपतये पशुपतये च नमः पशुपतय इति पशुपतये च नमो नमश्च च नम उग्रायोग्राय नमश्च च नम उग्राय नम उग्रायोग्राय नमो नम उग्राय च चोग्राय नमो नम उग्राय च स्वस्ति नो मिमीतामश्विना भगः स्वस्ति देव्यदीतिरनर्वणाः स्वस्ति पूषा असुरो दधातु नः स्वस्ति द्यावाः पृथिवी सुचेतुनाः स्वस्तये वायुमुपब्रवामहै सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः विश्वे देवानो अद्य स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवा आवन्तृभवः स्वस्तये स्वस्ति नो रुद्रः पात्वं हसः स्वस्ति मित्रावरुणा स्वस्ति पच्छे रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अधिते कृधि स्वस्ति पन्थामनुचरेम सूर्या चन्द्रमसा विव पुनर्ददताघ्नता जानता सङ्गमे मही स्वस्त्ययनन्तार्क्ष्यमरिष्टनेमिं महद्भूतं वायसं देवतानाम् असुरघ्नमिन्द्रसखं समत्सु बृहद्यशो नावमिवारुहेम अम्भोमुच माङ्गिरसङ्गयञ्च स्वस्त्यात्रेयं मनसा चतार्क्ष्यम् प्रयतपानिः शरणं प्रपद्ये स्वस्ति सम्बाधेष्वभयन्नो अस्तु शतमानं भवति भवति शतमानगं शतमानं भवति शतायुः शतायुर्भवति शतमानगं शतमानं भवति शतायुः शतमानमिति शतमानं भवति शतायुः शतायुर्भवति भवति शतायुः पुरुषः पुरुषः शतायुर्भवति भवति शतायुः पुरुषः
शतायुः पुरुषः पुरुषः शतायुः शतायुः पुरुषः शतेन्द्रियः शतेन्द्रियः पुरुषः शतायुः शतायुः पुरुषः शतेन्द्रियः शतायुरिति शता आयुः पुरुषः शतेन्द्रियः शतेन्द्रियः पुरुषः पुरुषः शतेन्द्रिय आयुष्यायुष शतेन्द्रियः पुरुषः पुरुषः शतेन्द्रिय आयुषे शतेन्द्रिय आयुष्यायुष शतेन्द्रियः शतेन्द्रिय आयुष्येवैवायुष शतेन्द्रियः शतेन्द्रिय आयुष्येव शतेन्द्रिय इति शत इन्द्रियः आयुष्येवैवायुष्यायुष्येवेन्द्रिय इन्द्रिय एवायुष्यायुष्येवेन्द्रिये एवेन्द्रिय इन्द्रिय एवैवेन्द्रिये प्रतिप्रतीन्द्रिय एवैवेन्द्रिये प्रति इन्द्रिये प्रतिप्रतीन्द्रिय इन्द्रिये प्रतितिष्ठति तिष्ठति प्रतीन्द्रिय इन्द्रिये प्रतितिष्ठति प्रतितिष्ठति तिष्ठति प्रतितिष्ठति तिष्ठतीति तिष्ठति शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति हरिः ओम्